नमो नमः। अद्य वार्षिकोत्सवे अहं केचित् श्लोकान् वदामि। भवन्तः सावधानेन मनसा शृण्वन्तु इति कामये। वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायको वन्दे वाणी विनायको भजे व्रजे कमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपीच्छगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम् नमामि कृष्णनागरम् विपदि धैर्यमथाभ्युदये क्षमा सदशिवा पटुतायुधि विक्रम यशसि चाभिरुचिर्व्यसनं श्रुतो प्रकृतिसिद्धमिदं हि महात्मनाम् वार्ता च कौतुकवती विमला च विद्या लोकोत्तरं परिमलश्चकुरङ्गनाभे तैलस्यबिन्दुरिवला ऋणितुरनिवारम् एतत्त्रयं प्रसरति स्वयमेव भूमो एतत्त्रयं प्रसरति स्वयमेव भूमो यत्र मन्दाकिनी पापसंहारिणी यत्र गोदावरी चारुपूजा